सुश्रवा कव्यवाह प्रतपपो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्धो महादुतिः पवित्रपादः पापरिरमरे पुरो नभो गतिः उत्तररोधोषकृतिः दुर्दोषो दुःसहो भया अमृतेशो मृतवपुरधर्मे धर्मः कृपाकरः भर्गो विवस्वानादितो योगाचारो दिवस्पत्या उदार कीर्तिरुद्भोगे वाङ्गयः सदा सन्मयः नक्षत्रमालिनाकेशः स्वाधिष्ठान सदाश्रयः चतुरवर्गफलो वैरी शक्तित्रय फलं निधिया निधानगर्भो व्याजोद्गिरीशो व्यालमर्दनः श्रीवल्लभः शिवारम्भः शान्तिरभद्रः समञ्जसः भूषयो भूतिकृता भूतिरभूषरो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी महावटुः परार्थवृत्तिरचो विविक्तः श्रुतिसागरः स्वभावभाद्रो मध्यस्थः संसारभय नाशनः वेदो वैदो वियगृताप्ता सर्वमरमुनीश्वरः सुरेन्द्रः करं कर्म कर्मकृतक कर्म योधो दक्षः द्वयोयुधोरधरादेशः संकल्पः सर्वरेपते परमार्थ गुरुवृद्धः सुचिराश्रितवत्सलः विष्णुरजस्रुरविभुरबन्धु यज्ञोऽसो यज्ञपालकः प्रभावेशुरग्रसेश्रुश्च लोकात्मा लोकभावनः केशवः केहि केशिहा काव्या कवे कालकर्ता कालशेषो वासुदेवः पुरुषतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो वेशवकसेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिषमानपुरुषोत्तमम् वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नारसिंहो महावीरो वक्रदंष्टो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुध्वजः गोविन्दो भूपतिर्गुप्ता भूपतिर्भुवनेश्वरः पद्मनाभो ऋषिकेशो दाता दामोदरः प्रभुः त्रिविक्रमस्त्रीलोकेशो ब्रह्मेशः प्रीतिवर्धनः वामनो दोषगमनो गोविन्दो गोपवल्लभः भक्तप्रियो चायुतो सत्तः सत्कीर्तिरग्रेते स्मृतिः कारुण्यं करुणो व्यासः पापः शान्ते वरदनः सन्न्यासे शास्त्र तत्त्वज्ञो मन्दिराद्रि निकेतनः बदरे निलयः शान्तः तपस्वी वैदुतप्रभो भूतवासो गुहावासः श्रीनिवासः श्रियः पते
मुदावास सत्यवास सनातनः पुरुषः पुष्करः पुण्य पुरुषक राक्षो महेश्वरः पूर्णमूर्ते पुराणयज्ञः पुरन्यतः प्रीतिवर्धनः संघे चक्रे गदे सांगे लंगले मुरले हले किरीटे कुंडले हारे मेखले कवचे ध्वजे योद्धाजे तामावेरा शत्रुजी शत्रु तापनः शास्ता शास्त्रकरः शास्त्रं शंकरः शंकरस्तुतः सारथीय सात्विकः स्वामी सामवेदा प्रियः समः पवनः संहतः शक्तिः संपूर्णंगः समृद्धिमानः स्वर्गतः कामदः श्रीदः कीर्तितो कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धे कृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः सर्वव्यापी जगन्नाथं सर्वलोकमहेश्वरः सर्गस्थित्याकृते देवः सर्वलोकसुखावहः अध्यय्यः शाश्वतोऽनन्तः क्षयवृद्धि विवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिर्निर्मुक्तो सत्तामात्रव्यवस्थितः अधिकारे विभुनित्यः परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवालोहिताक्षो दीप्ताशयो मितभासरः आजानो वावसुमुखिः सिंहस्कन्धो महाभुजः सत्यवान् गुरुसम्पन्नः स्वयतेजः सुदीप्तिमानः कालात्मा भगवान् कालः कालचक्र प्रवर्तकः नारायणः परज्योतिः परमात्मा सनातनः विश्वश्रेष्ठः विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसूरिदच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वः श्रीमानाश्रितवत्सलः सर्वज्ञः सर्वभूतेशः सर्वभूताय स्थितः अभ्यन्तरस्थः सच्चित्तानारायणः परः अनादिनिधनस्तथा प्रजापति पतिर्हरिः नरसिंहो ऋषिकेशः सर्वात्मा सर्वदेववशे जगतयस्तसतुषश्चैव प्रभुरनेता सनातनः कर्ता दाता विधाता च सर्वेषां प्रभुरेश्वरः सहस्रमूर्तिरविश्वात्मा विश्रुरविश्वदृग्व्ययः पुरारपुरुषस्रष्टा सहस्राक्षः सहस्रपातः तत्त्वं नारायणो विश्ववासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परज्योतेः परन्धामः पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः
वृदिवुहा रामः श्रीमान् महाविष्णुरा जिष्णुरदेवा हितावः तत्त्वात्मा तारक ब्रह्मा शाश्वतः सर्वसिद्धिदः अकारवाचो भगवान् श्रीर्भुः लीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिको सुखी कृपापीयूषजलधीयशरण्यः सर्वदेहिनां श्रीमन्नारायणः स्वामी जगदापतिरीश्वरः श्रीसहस्ररण्यो भूतानां संश्रिताभीष्टदायकानन्तः श्रीपतिरामो गुरवृन्देरगुरो महान् इति श्री रामसहस्रनाम स्तोत्रं सम्पूर्णम्। राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः परारेखैका प्रयोजनः विश्वामित्रप्रियोदान्तः शत्रुजिच्च शत्रुतापनः सर्वज्ञः सर्वदेवादिः शरणो वाले मर्दनः ज्ञानभाव्योपरि च छिद्धो वाग्मि सत्यव्रतः शुचिः ज्ञानगम्यो धीरप्रज्ञः खरध्वंसे प्रतापवान् दौत्यमानात्मवान् वीरो जितकुदूरि मर्दनः विश्वरूपो विशालाक्षः प्रभुः परिवृदोदराय गङ्गाधरः श्रीमान् कौसलेयो न सूयकः विपुलांशो महोरस्कः परमेष्ठी परायणः सात्यव्रतः सात्यसन्धो गुरुः परं धार्मिकः लोकज्ञो लोकवन्दश्च लोकात्मा लोककृतपरः अनादिर्भगवान् सेव्यो जितमायुरघुद्वयः रामोदयाकरोदक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नेतिमान् गोप्ता सर्वदेव मयूहरिः सुन्दरः पीतवासञ्च सूत्रकारः पुरातनः सौम्यो महर्षिः भूदण्डे सर्वज्ञः सर्वकोविदः कविः सुग्रीववरदः सर्वपुण्याधिकप्रदः भव्योजितारे संवर्गो महोदारो गणासनः शोकीरतिरादे पुरुषः कान्तः पुण्य कृतागमः अकलमसञ्चतुरबाहुः सर्वावसु
शान्तो घनश्यामः सर्वायुधा विशारदः आध्यात्मयुगनिलयः सुमेना लक्ष्मीराग्रजः सर्वतीर्थमयः सुरः सर्वयज्ञफलप्रदः यज्ञस्वरूपे यज्ञेषु जरामरणवर्जितः वैराश्रमकरो शत्रुजिता पुरुषोत्तमं विभीषण प्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्गेयः भूरः परपुरञ्जयः अनन्तरेष्टिरानन्दो धनुर्वेदो धनुर्धरः गुराकरो गुरश्रेष्ठः सच्चिदानन्द विग्रहः अभिवन्दो महाकायो विश्वकर्मा विशारदा विनीतात्मा वितरागस्तपस विश्वजनेश्वरः कल्याण प्रकृतिः कल्पः सर्वेशः सर्वकामदः अक्षयः पुरुषः साक्षी केवलः पुरुषोत्तमं लोकाध्यक्षो महामायो विवेशरवरप्रदः आनन्दविग्रहो ज्योतिरनुमतः प्रभुरव्ययः प्राजेष्णुः सहानुभूता सत्यवादे बहुश्रुतः सुखदः कारं कर्ता भवबन्ध विमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःख विमोचनकृता विदित्वमो विश्वकर्ता विश्वहर्ता च विश्वकृता नित्यो नियतकल्याणः सीताशोक विनाशकृता काकुत्स्थः पुण्डरीकाक्षो विश्वामित्र भयापः मारीचमथनो रामो विराधव पंडितः दोषप्रनाश नो रम्या किरीटे त्रिदशाधिपः महाधनुर्माकायो भीमो भीम पराक्रमः तत्त्वस्वरूपे तत्त्वज्ञत्ववादेषु विक्रमः भूतात्मा भूतकृतस्वामी कालज्ञानी महापटुः अनिरवेशो भूरग्राहे निष्कलङ्कः कलङ्कः कः स्वभावभद्रः शत्रुघ्नः केशवः स्थाणुरेश्वरः भूतादिः शम्भुरादित्यः स्थाविष्ठः शाश्वतो ध्रुवः कवचे कुण्डले चक्रे खङ्गे भक्ता जनप्रियः अमृत्युर्जन्मरहितः सर्वजिता सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिरघुर सागरः समः समात्मा समगो जटामुकुट मंडितः जियः सर्वभूतात्मा
तापसेनो महातपाः लोकार्यक्षो महाबाहुरा मृतो वेद वित्तमः सहस्रो वा शब्दतेह शास्ता विश्वयोनिर महादुतिः अतीन्द्रावृजितः पांशुरु पेन्द्रो वामनो बले धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः हंसो मरीचिर्गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पतिः सर्वदर्पिता सुरमर्दनः जनके वल्लभः पूज्यः प्रकटः प्रीतिवर्धनः सम्भवो ते जितेन्द्रियो वेदो निर्देशो जाम्बवत प्रभुः मदनो मतनो व्यापी विश्वरूपो निरञ्जनः नराय रुद्ररेय साधुरजटायु प्रीतिवर्धनः नैकरूपो जगन्नाथः शूरकाररहिता स्वभुः जितक्रोधो जिताराते प्लगवाधिपराज्य यदः वसुधाः सुभुजो नैकमायो भाव्य प्रबोधनः चण्डांशुः सिद्धिदः कल्पः शरणागतवत्सलः अगदोरुगहर्ता च मन्त्रज्ञो मन्त्रभावदः सौमित्रिवत्सलो दुर्यो व्यक्ता स्वरूपधृका वसिष्ठो ग्रामरेय श्रीमाननुकूलः प्रियवदः अतुलः शक्तिपूधिरासरासन विशारदः ज्येष्ठः सर्वगुरुपेतः शक्तिमासताट कण्टकः वैकुण्ठप्राणिनां कमठः कमलापतिः गोवर्धनधरो मत्स्यरूपः कारुण्यः सागरः कुम्भकैरप्रवृत्ता च गोपीगोपालसंवृतः मायावी व्याप्यको व्यापी दैरुकीय बलापः पिनाकमठनो वन्दा समर्थो गरुध्वजः लोकत्रयाश्रयो लोकचरितो भरताग्रजः श्रीधरः सन्दति लोकसाक्षी नारायणो बुधः मनोवेगे मनोरूपे पुरः पुरुषः पुंगवः यदो श्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजोदरोदरतारश्च तो मूर्तिर्महानिधिः चारुरमर्दनो दिव्यः शान्तो भरत वन्दितः शब्दाति गोवीरात्मा कोमलाङ्गा प्रजागरः लोकगर्भशेषसायी चिराब्धिनिलयो मलः आत्मयोनिरधीनात्मा सहस्राक्षः सहस्रपातः अमृतांशुर्महागर्भो निवृत्तविषयसप्रियः त्रिकालज्ञो मुनिः साक्षी विहाय सगतेः कृते परजन्यः कुमुदो भूतावासः कमललोचनः श्रीवत्सवक्षाः श्रीवासो विरहालक्ष राग्रजः लोकाभिरामो लोकारि
मर्दन सेवक प्रियः सनातन तमो मेघ श्यामलो राक्षस शांता कृता दिव्यायुधर श्रीमान प्रमेयो जितेन्द्रियः भूदेव वन्दो जनक प्रिय कृता प्रपितामह उत्तमः सात्वित्वः सत्यः सत्यसन्धस्त्रिविक्रमः सुव्रतः सुलभः सुष्मः सुधुसः सुखदः सुधिः दामोदरो च युतः साङ्गेर वामनो मधुराधिपः देवकी नन्दनः शौर्यः शूरः कैटभमर्दनः सप्तताल प्रवेता च मित्रवंश प्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सर ऋतुः पक्षो रायणं दिवसो युगः सतव्यो विविक्तो निर्लिप्पः सर्वव्यापी निराकुलः नः सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो सारात्मकः सर्वदुःखातिगो विद्याराशिः परं गोचरः शेषो विशेषो विगतकल्मषो रघुनायकः सर्वश्रेष्ठो वैरवाहो वैरो वैरगुरु ज्वलः कर्म साक्षयमरश्रेष्ठो देवदेवः सुखप्रदः देवादिदेवो देवर्षिर्देवासुर नमस्कृतः सर्वदेवमयं चक्रे सर्गपारे रदोत्तमः मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषव्ययः अहल्यापावनः स्वामी एति भक्तो वरप्रदः न्यायो न्यायेन ये श्रीमान्नयो नगधरो ध्रुवः लक्ष्मी विश्वमोभरा भरता देवेन्द्रो बलि मर्दनः वारारे मर्दनो यजवानुत्तमो मुनि सेवितः देवाग्रही शिवध्यान तत्परः परमं परः सामगेयः प्रिय क्रूरा पुण्यकीर्तेय सुलोचनः पुण्यः पुण्यादिकः पूर्व पुरः पुरयितारविः जटिलः कल्मो शोधान्त प्रभञ्जन विभा वसुः अव्यक्तलक्षरो व्यक्तो दशाश्च द्विपकेश्वरे कलानिधिः कलानातो कमलानन्द वरदनः जयजितारे सर्वादिः समनोभव भञ्जनः अलङ्करिष्णुरचरोरश्मिचु विक्रमोत्तमम् आशुवशब्दः पतियशब्दः गोचरो रञ्जनो रघुः नेयशब्दः प्रवरो माले स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्वः सहस्रपातौ सनातनतमः स्त्रगवी पेशलो जविनं वरः सत्यमांस खभिन्नाथः गदा पद्मरथाङ्ग वृतानिः निरीयो निर्विकल्पश्च चिद्रूपो वेतसाध्व
वसः शताननः सहस्राक्षः शतमूर्तिर्धनप्रभारितपुण्डरीकशयनः कठिनोऽत्रवैव च उग्रोग्रहपतिः श्रीमान् समर्थो नर्थनाशनः अधर्मशत्रुरक्षोधनः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुरदनागमः हिरण्यगर्भो ज्योतिषमानः सुललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रिय कृद्वशी नरो नराय रहस्यमः कत्परदि नीललोहितः रुद्रः पशुपतिः स्थाणु विश्वामित्रो द्विजेश्वरः मातामहो मातरिश्वा विरिञ्चो विष्टरस्त्रवा अच्छुभयः सर्वभूतानां चण्डः सत्य पराक्रमः वालकिल्लो महाकल्पः कल्पवृक्षः कलाधरः निदाधास्तपनो मोदः सलक्षरः पैरबलाप्रहृतः कमण्डलमतनो दिव्यः कम्बोग्रीव शिवप्रियः शङ्खो नीलशुनिसपन्नः सुलभशिशिरात्मकः